तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाडासमग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाडासमग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाडासमग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाडासमग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाडासमग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि भाडासमग्रमधकृत्करचाररम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम्।